श्री गुरुभ्यो नमः हरि श्रीमद्भागवतम कैंटो 12 द एज ऑफ डिटीरियोरेशन चैप्टर 1 द डिग्रेडेड डायनेस्टीज ऑफ कलियुग शुक उवाच योऽन्त्यपुरञ्जयो नाम पविष्यो बारहद्रतः तस्यामात्यस्तु शुनको हत्वा स्वामिनमात्मजम् प्रद्योत संज्ञं राजानं कर्ता यत्पालकः सुतः विशाखयूपस्तत्पुत्रो बबिता राजकस्ततः नन्दिवर्धनस्तत्पुत्रः पञ्चप्रद्योतनायिमे अष्टत्रिंशोत्तरशतम् भोक्ष्यन्ति पृथिवीं नृपाः शिशुनागस्ततो भव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मा तस्य सुतः क्षेत्रज्ञक्षेमधर्मजः विदिसारसुतस्तस्य जातशत्रुर्भविष्यति धर्मकस्तत्सुतो भावी धर्मकस्याजयस्मृतः नन्दिवर्धन आजेयो महानन्दिसुतस्ततः शिशुनागादशैवैते षष्ट्युत्तरशतत्रयम् समापोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठकलौ नृपाः महानन्दिसुतो राजन् शूद्रागर्भोद्भवो बली महापद्मपति कश्चिन् नन्दक्षत्र विनाशकृते ततो नृपा भविष्यन्ति शूद्रप्रायास्त्वधार्मिकाः स एकच्छत्रां पृथिवीम् अनुल्लङ्घितशासनः शासिष्यति महापद्मो द्वितीय इव भार्गवः तस्य चाष्टौ भविष्यन्ति सुमाल्यप्रमुखा सुताः य इमां पोक्ष्यन्ति महीं राजानश्च शतं समाः नवनन्दान् द्विजः कश्चेत् प्रपन्नान् उत्तरिष्यति तेषाम् अभावे जगति मौर्या बोक्ष्यन्ति वै कलौ स एव चन्द्रगुप्तं वै द्विजो राज्ये विशेक्ष्यति तत्सुतो वारिसारस्तु ततश्चाशोकवर्धनः सुयशा भविता तस्य सङ्गतः सुयशः सुतः शालीशोकस्ततस्तस्य सोमशर्मा भविष्यति शतदन्वा ततस्तस्य बबिता तद्बृहद्रतः मौर्या हेते दश नृपाः सप्तत्रिंशच्चतोत्तरम् समाभोक्ष्यन्ति पृथिवीं कलौ कुरुकुलोद्वह अग्निमित्रस्ततस्तस्मात् सुज्येष्ठो बबिता ततः वसुमित्रो भद्रकश्च पुलिन्दो बबिता सुतः ततो घोषः सुतस्तस्माद् वज्रमित्रो भविष्यति ततो भागवतस्तस्माद् देवभूतिः कुरूद्वः
शुन्गादशैते मोक्ष्यन्ति भूमिं वर्षशतादिकं ततकाण्वान् इयं भूमिर् यास्यत्यल्पगुणान् नृप शुन्गं हत्वा देवभूतिं काण्वोमात्यस्तु कामिनं स्वयं करिष्यते राज्यम् वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रः तस्य नारायणः सुतः खाण्वायना इमे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि मोक्ष्यन्ति वर्षाणां च कलौ युगे हत्वा काण्वं सुशर्माणम् तत्प्रुत्या वृषलो बली घां भोक्ष्यत्यन्द्रजातीयः कञ्चित्कालम् असत्तमः कृष्णनामात तद्भ्राता पविता पृथिवीपतिः श्रीशान्तकर्णस्तत्पुत्रः पौर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुत्रस्तस्माच्छिबिलको नृपः मेघस्वातिश्चिबिलकाद् अटमानस्तु तस्य च अनिष्टकर्माहालेयस्तलकस्तस्य चात्मजः पुरीशभीरुस्तत्पुत्रस्ततो राजा सुनन्दनः चकोरो बहवो यत्र शिवस्मातिरिन्दमः तस्यापि गोमती पुत्रः पुरीमान् पविता ततः मेदशिरा शिवस्कन्दो यज्ञश्रीस्तत्सुतस्ततः विजयस्तत्सुतो भाव्येश चन्द्रविज्ञः स लोमदिः एते त्रिंशन् नृपतयश्चत्वार्यब्दशतानि च षट्पञ्चाशच्च पृथिवीं वोक्ष्यन्ती कुरु नन्दन सप्तापीरा आवभृत्या दशगर्दपिनो नृपाः खन्काषोडशभूपाला भविष्यन्त्यतिलोलुपाः ततोष्टौ यवना भाव्याश् चतुर्दश तुरुष्ककाः भूयोदश गुरुण्डाश्च मौला एकादशैव तु एते भोक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवादिकां च नवतिं मौला एकादश क्षितिम् भोक्ष्यन्त्यब्दशतान्यङ्ग त्रीणीतै संस्थिते ततः किल किलायां नृपतयो भूतानन्दोत वङ्गिरिः शिशुनन्दिश्च तद्भ्राता यशोनन्दिप्रवीरकः इत्येते वै वर्षशतं भविष्यन्त्यधिकानि षट् तेषां त्रयोदशसुता पवितारश्च बह्लिकाः पुष्पमित्रोतराजन्यो धुर्मित्रोऽस्य तथैव च एककाला इमे भूपाः सप्तान्द्रा सप्तकौशलाः विदुरपतयो भाव्या निषदास्तत एव हि मागदानां तु पविता विश्वस्फूर्जिपुरञ्जयः खरिष्यत्यपरो वर्णान् पुलिन्दयदुमद्रकान् प्रजाश्च ब्रह्मभूयिष्ठाः स्थापयिष्यति धुर्मतिः वीर्यवान् शत्रमुत्साद्य पद्मवत्यां स वैपुरी अनुगङ्गम् आप्रयागम्
क्षुप्तां बोक्ष्यति मेदिनीं सौराष्ट्रामन्त्याभिराश्च शूरा अर्बुदमालवाः व्रात्याद्विजा भविष्यन्ति शूद्रप्राया जनाधिपाः सिन्धोस्तटं चन्द्रभागां कौन्तीं काश्मीरमण्डलम् भोक्ष्यन्ति शूद्रा व्रात्याद्या म्लेच्छाश्च ब्रह्मवर्चसः तुल्यकाला इमे राजन् म्लेच्छप्रायाश्च भूभृतः एते धर्मानृतपराः फल्गुदास्तीव्रमन्यवः स्त्रीबालघोद्विजग्नाश्च परदारधनादृताः उदिताष्टमितप्राया अल्पसत्त्वाल्पकायुषः असंस्कृता क्रियाहीना रजसा तमसा प्रुताः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्यरूपिणः धन्नातास्ते जनपदास् तच्छीलाचारवादिनः अन्योन्यतो राजभिश्च क्षयं यास्यन्ति पीडिताः हरिः ॐ तत्सत्।